സദാശിവസമാരംഭാം ശങ്കരാചാര്യമധ്യമാം അസ്മദാചാര്യപര്യന്താം വന്ദേ ഗുരുപരമ്പരാം. ആചാര്യം ചിന്മയം വന്ദേ ഗീതാശാസ്ത്രപ്രചാരകം. വ്യാകരണശാസ്ത്രസ്യ മൂലഭൂതാനാം സിദ്ധാന്താനാം പ്രതിപാദനം പാണിനിനാ न कृतमस्ति, परन्तु पश्चात्काले भाष्यकारात् पूर्वं व्याडिना सङ्ग्रहे कृतं. महाभाष्यस्य तत्र स्थाने किञ्चिदिव व्याडेः सिद्धान्तः प्रदर्शितः अस्ति. सम्पूर्णतया व्याकरणस्य मूलभूतसिद्धान्ताः तत्र प्रतिपादिताः न सन्ति, परन्तु सर्वत्रापि मूलभूतं किमपि तत्त्वं निहितमस्ति इति सर्वैः ज्ञायते. पाणिनिना तु प्रायोगिकव्याकरणस्य लघुना उपायेन पठनाय ग्रन्थः लिखितः, अष्टाध्यायी नाम. तत्र व्याख्यानं कृतमस्ति बृहत् पतञ्जलिना आचार्येण महाभाष्यं नाम. परन्तु व्याकरणशास्त्रस्य अधिष्ठानभूताः सिद्धान्ताः पठनीयाः. एवञ्च ते सिद्धान्ताः कथं ज्ञातुं शक्यन्ते, तदर्थं विस्तृतपठनं कुत्र अस्ति इति वयं चिन्तयामः. तर्हि पश्चात्काले प्रायेण क्रिस्तोः पश्चात् 5मे शतके वाक्यपदीयकारः भर्तृहरिः स्वकीये वाक्यपदीये 3 काण्डेषु सिद्धान्तानां प्रतिपादनं कृतवान्. ततः परं तादृशसिद्धान्तानां सम्यक् अवगमनाय तद्वत् शिष्याणां बोधनाय च प्रयासाः कृताः सन्ति. भट्टोजिदीक्षितः अस्ति सिद्धान्तकौमुद्याः कर्ता. सिद्धान्तकौमुदी नाम वस्तुतः सिद्धान्तानां कौमुदी न, परन्तु सूत्राणाम् अर्थविशदीकरणं तत्र अस्ति. उदाहरणमपि सम्यक् दत्तमस्ति. वस्तुतः यथा न्यायाधिपः कश्चन सर्वान् वादान् श्रुत्वा निर्णयं प्रदर्शयति, तद्वत् सूत्रस्य विषये ये अर्थप्रतिपादनविशेषाः सन्ति तेषां कः अर्थः सम्यक् स्वीकरणीयः इति रीत्या स्वीकृत्य भट्टोजिदीक्षितः तत्र विशदं निर्णयं कृतवान् अस्ति. ततः प्रयोगे विद्यमानानां शब्दानां सुबन्तानां वा तिङन्तानां वा समासस्य वा पुनः शब्दानां योजना वा तत्र सर्वत्रापि संशयं विना ज्ञानं भवति इति वयं जानीमः. तेन महोदयेन भट्टोजिदीक्षितेन वैयाकरणसिद्धान्तानां मूलभूतसिद्धान्तानां प्रतिपादनाय कारिकाः निर्मिताः. एवञ्च स्वयमेव तेन कारिकाः निर्मिताः सन्ति. तद्वत् वाक्यपदीयाद्वा अन्यतः वा गृहीताः कारिकाः अपि सन्ति. ताः कारिकाः स्वीकृत्य वैयाकरणमतोन्मज्जनं नाम ग्रन्थं कृतवान् अस्ति. पुनः तस्य व्याख्याभूतं वैयाकरणभूषणसारनामकं पुस्तकं कौण्डभट्टेन विरचितमस्ति.
कौण्डभट्टः भट्टोजिदीक्षितस्य जायसः रङ्गोजीभट्टस्य पुत्रः एवञ्च पितृव्यस्य भट्टोजिदीक्षितस्य वैयाकरणमतोन्मज्जनं नाम ग्रन्थस्य उपरि व्याख्यानरूपेण कौण्डभट्टेन वैयाकरणभूषणम् अन्यदपि नाम अस्ति बृहद्वैयाकरणभूषणम् इति पुस्तकं रचितवान् कौण्डभट्टः। कौण्डभट्टस्य एव विशेषतः विचारेण वैयाकरणभूषणसारः इति लघुग्रन्थः अपि अस्ति। पुनः लघुवैयाकरणभूषणम् अपि अस्ति। तत्र प्रामाणिकतया पुनः व्याख्यान सौष्ठवेन च वैयाकरणभूषणसारस्य लोके प्रसिद्धिः जाता। अतः वैयाकरणभूषणसारः पश्चात्काले व्याकरणशास्त्रकुतुकिभिः अधीयमानः आसीत्। एवञ्च वैयाकरणभूषणसारम् इदानीं वयं पठामः। तत्र वैयाकरणभूषणसारे यथा अन्येषु ग्रन्थेषु तथा आरम्भे मङ्गलम् अस्ति। एवञ्च मङ्गलं करणीयं मङ्गलम् आचरणीयं ग्रन्थादौ इति पुरातनी रीतिः अस्ति। एवं किं प्रयोजनमित्युक्ते ग्रन्थस्य निर्विघ्नपरिसमाप्तिः। एवञ्च निर्विघ्नपरिसमाप्तिः प्राप्यते अनेन मङ्गलाचरणेन इति कृत्वा मङ्गलाचरणं ग्रन्थकारेण करणीयम् इति प्रथा। ग्रन्थात् बहिरपि मङ्गलाचरणं कर्तुं शक्यते, परन्तु ग्रन्थस्य आरम्भे मङ्गलाचरणस्य प्रयोजनं तु शिष्याः अपि पठन्तु नाम, शिष्याः अपि जानन्तु नाम निर्विघ्नपरिसमाप्त्यर्थं मङ्गलम् आचरणीयमिति। अत एव ग्रन्थस्य आरम्भे तत्रैव मङ्गलं निबध्यते। अत्र भूषणसारे मङ्गलं निबध्यते। एवञ्च भूषणसारस्य पठनारम्भे अस्माभिरपि तद् मङ्गलं पठनीयमस्ति। तत्र मङ्गलम् एवं भवति। श्रीलक्ष्मीरमणं नौमि गौरीरमणरूपिणं स्फोटरूपं यतः सर्वं जगदेतद्विवर्तते। श्रीलक्ष्मीरमणं नौमि गौरीरमणरूपिणं यतः स्फोटरूपं सर्वमेतज्जगद्विवर्तते। तत्र श्रीलक्ष्मीरमणमिति भगवतः विष्णोः नाम श्रीलक्ष्मीरमणः। श्री नाम सकलविधसम्पत् इति चिन्त्यतां नाम। एवञ्च तादृश सकलविधसम्पद्युक्ता लक्ष्मी अस्ति। तद्वत् लक्ष्मीरमणः अपि सकलविधसम्पद्युक्तः। एवञ्च लक्ष्म्याः रमणः रमयति इति रमणः सुखदाता। लक्ष्म्याः रमणः लक्ष्मीरमणः सः कीदृशः श्रीयुक्तः भवति। श्रीयुक्तः लक्ष्मीरमणः। एवञ्च श्रीयुक्तं लक्ष्मीरमणं नौमि इत्यस्य कर्म भवति श्रीलक्ष्मीरमणमिति। पुनः विष्णोः अपरं विशेषणमपि दीयते गौरीरमणरूपिणं। गौरी अस्ति पार्वती देवी जगन्माता। गौर्याः रमणः
രമയതീതി രമണഃ ഗൗര്യാഹ രമണഃ ഗൗരീരമണഃ ഗൗരീരമണസ്യ രൂപം ഗൗരീരമണരൂപം ഗൗരീരമണസ്യ രൂപം അസ്യ അസ്തി ഇതി ഗൗരീരമണരൂപീ ഏവഞ്ച തം ഗൗരീരമണരൂപിണം ലക്ഷ്മീരമണം ശ്രീലക്ഷ്മീരമണം നൗമി ഇതി തത്ര അർത്ഥഃ സമ്യക് ജ്ഞാതും ശക്യത്തെ എവഞ്ച ശിവസ്യ ഗൗരീരമണഃ ശിവഃ ഭവതി എവഞ്ച ശിവരൂപേണാപി ലക്ഷ്മീരമണഃ വിഷ്ണുരേവ വർത്തത്തെ ഇതി എവഞ്ച ഉഭയോः ഏകത്വം എവഞ്ച വിഷ്ണുः शिवात् भिन्नः नास्ति शिवः अपि विष्णोः भिन्नः नास्ति यद्यपि एकस्मिन् काले एवञ्च वैष्णवानां शैवानां च परस्परं विरोधः आसीत् एवञ्च पृथक्तया शिवस्य पूजनम् अन्यथा विष्णोः पूजनं यः विष्णोः भक्तः सः शिवस्य निन्दां करोति यः शिवस्य भक्तः अस्ति सः विष्णोः निन्दां करोति एतादृशं किमपि वस्तुतः उद्दिष्टं नास्ति पुराणेषु सर्वत्रापि द्वयोः एकत्वं प्रतिपाद्यते अथवा एकस्य मुख्यत्वं तर्हि अपरोपि तस्य सहायकः इत्येव उच्यते एतादृशमस्ति अत्र अतः अत्र वस्तुतः अयं विष्णुभक्तः अस्ति कौण्डभट्टः एवम् अतः विष्णोः भक्तः चेदपि शिवमपि विष्णोः एव अपरं रूपम् इति कृत्वा ध्यायति श्रीलक्ष्मीरमणं गौरीरमणरूपिणं श्रीलक्ष्मीरमणं नौमि इति पुनः अस्माकं वैयाकरणानां मुख्यं तत्त्वं तु स्फोटः स्फोटः इत्युक्ते सर्वेषां शब्दानां मूलभूतं तत्त्वं स्फोटः अस्ति एवञ्च स्फोटरूपमपि भवति लक्ष्मीरमणः स्फोटस्य रूपम् अस्य अस्ति इति स्फोटरूपः इत्यपि अस्तु नाम एवञ्च स्फोटरूपः भवति लक्ष्मीरमणः विष्णुः स्फोटरूपः भवति एवञ्च वैयाकरणानाम् अभिमतरीत्या स्फोटः एव विष्णुः भवति स एव शिवः भवति इति कृत्वा स्फोटरूपं विष्णुम् अपि नौमि एवञ्च गौरीरमणरूपिणं स्फोटरूपं श्रीलक्ष्मीरमणं नौमि नमस्करोमि यतः यस्मात् विष्णोः स्फोटरूपात् एतत् सर्वं जगत् विवर्तते एवञ्च स्फोटस्य विवर्तः वस्तुतः अद्वैतिनां मते ब्रह्मैव सत्यम् एकं सत् ब्रह्म तद्ब्रह्म एव घटपटादिरूपेण वा जगद्रूपेण वा जन्तुरूपेण वा मनुष्यरूपेण वा सर्वप्रकारेणापि भासते वस्तुतः विवर्तोपादानं प्रपञ्चस्य जगतः विवर्तोपादानं ब्रह्मैव तद्ब्रह्मैव वेदान्तिनाम् अद्वैतिनां यद्ब्रह्म तदेव अस्माकं स्फोटरूपेण वर्तते वयं वैयाकरणाः शब्दस्य तत्त्वं स्फोटः इति वदामः अत एव भर्तृहरिः वाक्यपदीयस्य आरम्भे उक्तवान् अनादिनिधनं ब्रह्म शब्दतत्त्वं यदक्षरं विवर्तते अर्थभावेन प्रक्रिया जगतो यतः इति एवञ्च तद्ब्रह्म शब्दतत्त्वं तदेव अस्माकं स्फोटः इत्यपि अवश्यं ज्ञातव्यम् एवं यस्मात् स्फोटरूपात् विष्णोः एतत् जगत् सर्वं विवर्तते तं लक्ष्मीरमणं लक्ष्मीपतिं सकल ऐश्वर्ययुक्तं सकलसम्पद्युक्तं च अहं नौमि ततः
അശേഷഫലദാതാരം ഭവാബ്ധിതരണേ തരിം ശേഷാശേഷാർത്ഥലാഭാർത്ഥം പ്രാർത്ഥയേ ശേഷഭൂഷണം. പ്രഥമകാരികായാം മംഗളാചരണേ വിഷ്ണോः സ്തുതിः കൃത. परन्तु तत्रापि परमेश्वरस्य अपरं रूपं विष्णुः इति रीत्या प्रतिपादनं कृतम् इदानीमेव वयं श्रुतवन्तः. अनन्तरं शिवस्य स्तुतिं करोति. अशेषफलदातारं भवाप्तितरणे तरिं शेषाशेषार्थलाभार्थं प्रार्थये शेषभूषणम्. अहं शेषभूषणं प्रार्थये. कीदृशं शेषभूषणम्? अशेषफलदातारं भवाप्तितरणे तरिं शेषभूषणं प्रार्थये. किमर्थं प्रार्थये? शेषाशेषार्थलाभार्थं प्रार्थये. अशेषफलदातारमिति कथनम् अशेषस्य किमपि न अवशिष्यते सम्पूर्णस्य इत्यर्थः. अशेषस्य एवञ्च किमपि ज्ञातम् अज्ञातं तिष्ठतु सर्वमपि ज्ञातं भवतु इति कृत्वा तादृशज्ञानमेव अशेषफलम्. अस्माकं जीविते लौकिकस्य आध्यात्मिकस्य च फलस्य प्राप्तिः आवश्यकी अस्ति. एवञ्च अशेषस्य फलस्य दाता भवति कः? शेषभूषणः. अशेषफलदाता तम् अशेषफलदातारम् एवञ्च लौकिकानाम् आध्यात्मिकानां च फलानां दातारम्. वैयाकरणानां कृते सर्वशास्त्रस्य ज्ञानदातारम्. पुनः भवाब्धितरणे तरिं. भवः संसारः, संसारः एव अब्धिः, संसाराब्धिः भवाब्धिः. भवाब्धेः तरणं लङ्घनम् एवञ्च भवाब्धेः उल्लङ्घने तरिः तीर्यते अनया इति तरिः नौका एवञ्च भवसागरस्य संसारसागरस्य तरणाय उपयुक्ता नौका भवति कः? शेषभूषणः. एवञ्च भवाप्तितरणे संसारसागरणे नौकाभूतं शेषभूषणं. शेषः नागः शिवस्य आभरणं. शेषः भूषणं यस्य सः शेषभूषणः परमशिवः. एवञ्च परमशिवम् अहं प्रार्थये. शेषाशेषार्थलाभार्थं शेषस्य अशेषाणाम् अर्थानां लाभार्थं प्राप्त्यर्थं. शेषः कः अस्ति? शेषः भगवतः आभरणभूतः नागः अस्ति. स एव नागः पतञ्जलिरूपेण अवतीर्णः. शेषावतारः पतञ्जलिः. एवञ्च शेषस्य शब्दाः सन्ति. शेषेण प्रयुक्ताः शब्दाः कुत्र? महाभाष्ये. एवञ्च महाभाष्ये शब्दाः सन्ति. तेषां शब्दानाम् अशेषाणाम् अर्थानां लाभार्थं प्राप्त्यर्थम्. एवञ्च शेषः पतञ्जलिः, शेषावतारः पतञ्जलिः. शेषावतारेण पतञ्जलिना ये शब्दाः उक्ताः तेषां सर्वेषामपि शब्दानाम् अर्थलाभार्थम् अर्थानाम् उपलब्ध्यर्थम् अहं शेषभूषणं शिवं प्रार्थये. एवञ्च अहं प्रार्थनां करोमि शेषभूषणस्य नमस्कारेण साकं प्रार्थनां करोमि. किमर्थं? महाभाष्यस्य सर्वेषां शब्दानां महाभाष्यस्य सम्पूर्णतया इति यावत् अर्थज्ञानार्थं शेषभूषणं प्रार्थये इति
मङ्गलस्य द्वितीयकारिकायाः आशयः अस्ति। पुनः अनन्तरम् अस्ति कारिका। पाणिन्यादिमुनीन् प्रणम्य पितरं रङ्गोजिभट्टाभिधं द्वैतध्वान्तनिवारणादिफलिकां पुंभाववाग्देवतां डुण्ठिं गौतमजैमिनीयवचनव्याख्यातदूषितान् सिद्धान्तानुपपत्तिभिः प्रकटये तेषां वचो दूषये। पाणिन्यादिमुनीन् प्रणम्य पितलं रङ्गोजिभट्टाभिधं द्वैतध्वान्तनिवारणैकफलिकाम् इति एकः पाठः, द्वैतध्वान्तनिवारणादिफलिकाम् इति अपरः पाठः। उभयतापि साधु। पुंभाववाग्देवतां ठुण्डिं गौतमजैमिनीयवचनव्याख्यातदूषितान् सिद्धान्तान् उपपत्तिभिः प्रकटये तेषां वचो दूषये। अत्र पाणिन्यादिमुनीन्, पाणिन्यादयः मुनेः सन्ति। त्रिमुनिव्याकरणमिति सर्वे जानन्ति। त्रयः मुनेः पाणिनिः, कात्यायनः, पतञ्जलिः इति। पाणिनिः सूत्रकर्ता, कात्यायनः वार्तिककारः, पतञ्जलिः भाष्यकारः। एवञ्च पाणिन्यादिमुनीन् इत्यस्य आशयः व्याकरणस्य मुनित्रयम्। एवञ्च प्रथमः प्रणामः मुनित्रयस्य। एवञ्च मुनित्रयं नमस्कृत्य इति यथा अन्यत्र उक्तं तद्वत्र पाणिन्यादिमुनीन्। पुनः ऋषिणा प्रथमं विष्णोः नमस्कारः कृतः, ततः परमशिवस्य नमस्कारः कृतः। अतः अनन्तरं स्वकीयशास्त्रप्रवर्तकानां पाणिनि, कात्यायन, पतञ्जलीनां नमस्कारः क्रियते यत्र तेन साकं स्वस्य पितुः रङ्गोजिभट्टस्यापि नमस्कारः क्रियते। एवञ्च पाणिन्यादिमुनेः सर्वे प्रसिद्धाः व्याकरणशास्त्रप्रवर्तकाः। रङ्गोजिभट्टस्य विषये पितुः, स्वकीयपितुः रङ्गोजिभट्टस्य विषये कौण्डभट्टेन उच्यते द्वैतध्वान्तनिवारणैकफलिकां पुंभाववाग्देवतामिति। एवञ्च पिता अपि देवता भवति। कीदृशी देवता? पुंसः भावः स्वरूपम् आकारः यस्याः सा पुंभावा। पुंभावा वाग्देवता, वाक् एव देवता। एवञ्च वाग्देवता नाम सरस्वती। एवञ्च पुंभावा पुरुषाकारा वाग्देवता सरस्वती एव स्वकीयः पिता इति कौण्डभट्टस्य मतम्। तादृशवाग्विलासः, सरस्वत्याः अनुग्रहेण वाग्विलासः सम्यक् अस्ति रङ्गोजिभट्टस्य। एवञ्च रङ्गोजिभट्टः इति अभिधा यशः रङ्गोजिभट्टाभिधः तं रङ्गोजिभट्टाभिधं रङ्गोजिभट्टनामकं पितरं कीदृशं पितरं पुंभाववाग्देवतां रङ्गोजिभट्टाभिधं पितरम्। एवञ्च पुंभाववाग्देवतायाः विशेषणमस्ति द्वैतध्वान्तनिवारणैकफलिकां। द्वैतम् एव ध्वान्तः, अन्धकारः। तस्य द्वैतध्वान्तस्य निवारणमेव एकं फलं यस्याः सा द्वैतध्वान्तनिवारणैकफला। द्वैतध्वान्तनिवारणैकफला एव द्वैतध्वान्तनिवारणैकफलिका। एवञ्च पुंभाववाग्देवतायाः ध्यानेन
उपासनया किं प्राप्यते द्वैतध्वान्तनिवारणं भविष्यति एवञ्च द्वैतध्वान्तस्य द्वैतं नाम किं द्वैतमित्युक्ते द्विधा इतं द्विधा अवगतम् एवञ्च ईश्वरः अस्ति ईश्वरात् भिन्नः प्रपञ्चः अस्ति जगदस्ति भिन्नं ब्रह्मणः भिन्नं जगदस्ति एवञ्च एतत् सर्वं प्रपञ्चम् अयं प्रपञ्चः एषः संसारः एकः ततोपि वास्तविकं तत्त्वम् एकमेव अस्ति ब्रह्मैव तद् एवञ्च द्विविधमस्ति इति द्वैतिनां मतं मध्वाचार्यादीनां मतमस्ति परन्तु अद्वैतसिद्धान्ते एकमेव तत्त्वमस्ति अतः वस्तुतः एकमेव तत्त्वं ब्रह्मैव तत्त्वं सत्यं भवति इति अद्वैतिनः जानन्ति वैयाकरणानामपि एकमेव तत्त्वमस्ति तत्तत्त्वं शब्दब्रह्म इति वा स्फोट इति वा वयं वदामः एवञ्च अस्माकं द्वैतमित्युक्ते अन्धकारः एव अज्ञानान्धकारः भवति एवञ्च द्वैतं नाम अज्ञानान्धकारः तस्य निवारणमेव एकं फलमस्ति पुंभाववाग्देवतायाः एवञ्च तादृशद्वैतस्य अज्ञानस्य निवारणं फलं यस्याः प्राप्यते सा द्वैतध्वान्तनिवारणैकफलिका तां पुंरूपवाग्देवतां पुंभाववाग्देवतां पितरं रङ्गोजिभट्टाभिधं पितरम् एवं पाणिन्यादिमुनीन् तदनन्तरं द्वैतध्वान्तनिवारणैकफलिकां पुंभाववाग्देवतां रङ्गोजिभट्टाभिधं पितरं ततः ठुण्टिं प्रणम्य ठुण्टिः क्वचित् डुण्ठिः इत्यपि धातुपाठे डुठि इति धातुः नास्ति परन्तु ठुण्टिः अथवा डुण्टिः इति गणेशस्य भगवतः गणपतेः नाम यत्र कुत्रापि आगतमिति कृत्वा ठुडि अन्वेषणे इति धातुं प्रकल्प्य सङ्कल्प्य ठुण्ठति भक्तानां विघ्नान् विनाशयितुम् इति ठुण्टिः गणपतिः गणपतिः किं करोति स्वस्य भक्तानां सर्वानपि विघ्नान् अन्विष्य नाशयति विनयति अतः विनायकः तं विनायकम् एवञ्च इदानीं पाणिन्यादिमुनीन् द्वैतध्वान्तनिवारणैकफलिकां पुंभाववाग्देवतां रङ्गोजिभट्टाभिधं पितरं पुनः ठुण्टिं प्रणम्य अहं प्रकटये किं प्रकटये सिद्धान्तान् प्रकटये सिद्धान्तान् व्याकरणसिद्धान्तान् व्याकरणस्य मूलभूतान् सिद्धान्तान् व्याकरणशास्त्रस्य मूलभूतानि तत्त्वानि उपपत्तिभिः प्रकटये उपपत्तिभिः एवञ्च सिद्धान्तानां साधन समर्थाभिः युक्तिभिः युक्तिप्रतिपादनेन प्रकटये सिद्धान्तान् उपपत्तिभिः उपपत्तेः भवन्ति साधिकाः युक्तेः एवञ्च व्याकरणमूलभूतसिद्धान्तानां साधिकाभिः युक्तिभिः तादृशयुक्तीनां प्रदर्शनैः अहं सिद्धान्तान् वैयाकरणसिद्धान्तान् प्रकटये एवञ्च
किमर्थम् एवं करणीयमस्ति इत्युक्ते वैयाकरणाः सिद्धान्ताः दूषिताः भवन्ति। एवञ्च दोषदर्शिनः लोके सन्ति। अत्र व्याकरणशास्त्रे व्याकरणसिद्धान्तेषु च दोषदर्शिनः सन्ति। के ते? गौतमजैमिनीयवचनव्याख्यातारः सन्ति। गौतमः अस्ति न्यायशास्त्रप्रणेता, जैमिनिः अस्ति मीमांसाप्रवर्तकः। एवञ्च गौतमश्च जैमिनिश्च गौतमजैमिनी तयोः इदं गौतमजैमिनीयवचनं गौतमजैमिनीयं गौतमजैमिनीयं वचनं गौतमस्य वचनानि सन्ति न्यायशास्त्रे, गौतमस्य जैमिनेः वचनानि सन्ति मीमांसाशास्त्रे। एवञ्च न्यायशास्त्रस्य व्याख्यातृभिः तथा मीमांसाशास्त्रस्य व्याख्यातृभिः गौतमेन यत् शास्त्रम् उक्तं तस्य वचनं तद्, तादृशवचनस्य गौतमन्यायशास्त्रस्य व्याख्यातृभिः तथा जैमिनेः शास्त्रमस्ति मीमांसाशास्त्रं, तस्य व्याख्यातृभिश्च दूषिताः सिद्धान्ताः। एवञ्च व्याकरणशास्त्रे ते स्वकीय इच्छानुसारेण स्वकीयव्युत्पत्त्यनुसारेण उद्भावितान् दोषान् एवञ्च तैः दूषितान् सिद्धान्तान् अहम् उपपत्तिभिः प्रकटये। अयमाशयः अहं तत्र तेषां दोषाणां परिहारं कृत्वा अहं प्रदर्शयामि। पुनः न केवलं तत् तेषां वचो दूषये, तेषां व्याख्यातॄणां गौतमस्य न्यायशास्त्रस्य व्याख्यातृभिः यः दूषणमुक्तं तेषां दूषणयुक्तं यद्वचः अस्ति तद्वचः अहं दूषये। तद्वत् मीमांसकानां मीमांसादर्शनस्य व्याख्यातॄणां दोषयुक्तं वचः अस्ति तद्वचः अहं दूषये। तत्रापि दोषान् अहं प्रदर्शयामि। तत्र गौतमस्य वस्तुतः पाणिनिं प्रति जैमिनेः वा पाणिनिं प्रति विरोधः नास्ति, द्वेषः नास्ति, परन्तु दोषदर्शनं कैः क्रियते? व्याख्यातृभिः क्रियते दोषदर्शनम्। एवञ्च तेषां व्याख्यातॄणां दोषयुक्तं यद्वचः अस्ति तत्र दोषं दर्शयामि। एवञ्च तेषां वचनानि अहं दूषये। किमर्थं दूषये? एवञ्च दोषप्रदर्शनमेव मम कर्म नास्ति। ते अस्माकं सिद्धान्तेषु दोषान् उक्तवन्तः, विद्यमानदोषान् न, तैः कल्पितान् दोषान्। तेषाम् आचार्याणां गौतमजैमिनिप्रभृतीनां परस्परं विरोधः नास्ति, ते दोषं न पश्यन्ति, परन्तु ये ते व्याख्यातारः दोषं प्रकटितवन्तः वस्तुतः दोषाः न सन्ति। एवमपि तैः दोषाः उद्भाविताः, अविद्यमानाः दोषाः उद्भाविताः, तान् दोषान् अहं दूषये। एवञ्च तत्रैव मम प्रवृत्तिः, न तु दोषदर्शनम् अस्माकं स्वभावः। कौण्डभट्टस्य दोषदर्शनं स्वभावः नास्ति,
दोषप्रदर्शनमपि अपरदोषप्रदर्शनमपि स्वभावो नास्ति, परन्तु ते दोषान् उक्तवन्तः इति कृत्वा तेषां दोषाणां निवारणं निराकरणं करणीयमिति कृत्वा अहं तत्र युक्तिः प्रदर्शयामि, युक्तिभिः एवं च दोषानपि तिरस्करोमि इति आशयः। इदानीं कौण्डभट्टेन कृतं मङ्गलम् अस्माभिः अवगतं। पुनः भट्टोजिदीक्षितेन व्याकरणकारिकासु अर्थात् वैयाकरणमतोन्मज्जनमिति नाम्ना प्रसिद्धासु कारिकासु आरम्भे मङ्गलप्रदर्शनं कथं तदेव तत्र अवतारयति कौण्डभट्टः। प्राणीप्सितप्रतिबन्धकव्यूहोपशमनाय कृतं श्रीपतञ्जलिस्मरणरूपं मङ्गलं शिष्यशिक्षार्थं निबध्नश्चिकीर्षितं प्रतिजानीते। प्रारिप्सितप्रतिबन्धकव्यूहोपशमनाय प्रारब्धुम् इष्टस्य प्रारिप्सितस्य ग्रन्थस्य प्रतिबन्धकानां विघ्नानां व्यूहः समूहः तस्य उपशमनाय एवञ्च प्रारब्धमिष्टस्य ग्रन्थस्य कारिकारूपस्य ग्रन्थस्य ये विघ्नाः भविष्यन्ति तेषां विघ्नानां यः समूहः भवेत् इति विचारेण तस्य व्यूहस्य उपशमनाय शमनाय कृतं भट्टोजिदीक्षितेन स्वयमेव कृतं मङ्गलम् अस्ति। मङ्गलस्य स्वभावः कः? श्रीपतञ्जलिस्मरणरूपं मङ्गलम्। श्रीयुक्तस्य पतञ्जलेः स्मरणम् एव, तादृशस्मरणमेव मङ्गलस्य रूपं। श्रीपतञ्जलिस्मरणरूपं मङ्गलम्। किमर्थम् एवं च क्रियते इति चेत् शिष्यशिक्षार्थं, शिष्याणां शिक्षार्थं निबध्नन् एवञ्च शिष्याणां शिक्षार्थमेव निबध्नाति, ग्रन्थे लिखति। एवञ्च निबन्धः नाम ग्रन्थे प्रतिपादनम्। एवञ्च स्वकीयग्रन्थस्य आरम्भे मङ्गलं निबध्नाति भट्टोजिदीक्षितः। किमर्थं? शिष्याणां शिक्षार्थम्। एवञ्च मम शिष्याः अपि जानन्तु नाम, तेपि पठन्तु नाम मङ्गलं, तदर्थम्। एवं स्वकीयग्रन्थस्य आरम्भे मङ्गलस्य निबन्धनं कुर्वन् चिकीर्षितं स्वयमेव कर्तुं वाञ्छितम् अपि वस्तु प्रतिजानीते वदति इत्याशयः। एवञ्च कारिकया उच्यते तत्र भट्टोजिदीक्षितेन। फणिभाषितभाष्यार्थेः शब्दकौस्तुभ उत्सृतः तत्र निर्णीत एवार्थः संक्षेपेणेह कथ्यते। फणिभाषितभाष्यार्थेः, फणि पूर्वमेव उक्तं, फणि वस्तुतः नागः परमेश्वरस्य भूषणभूतः शेषः। शेषस्य अवतारः एव पतञ्जलिः इति कथा अस्ति। एवञ्च फणिना शेषावतारभूतेन पतञ्जलिना भाषितं भाष्यमस्ति, उक्तं भाष्यमस्ति।
तादृशभाष्यमेव अप्तिः फणिभाषितभाष्याप्तिः महासमुद्रः। एवञ्च शब्दशास्त्रमपि समुद्रः भवति। एवञ्च शब्दशास्त्रस्य प्रतिपादनाय सूत्रादिभिः यत् शास्त्रं कृतमस्ति व्याकरणशास्त्रं, तस्य व्याकरणशास्त्रस्य सम्यक् प्रतिपादकं महाभाष्यम् अस्ति, पतञ्जलिना विरचितं। तत् महाभाष्यम् अप्तिः भवति, महासमुद्रः भवति। एवञ्च तस्मात् फणिभाषितभाष्याप्तेः शब्दकौस्तुभः उत्सृतः। शब्दकौस्तुभः नाम ग्रन्थः मया उत्सृतः। एवञ्च शब्दशास्त्रस्य तत्त्वानां सङ्ग्रहभूतः ग्रन्थः शब्दकौस्तुभः। वस्तुतः महाभाष्यादुद्धृतः। एवञ्च महाभाष्यादेव स्वीकृताः आशयाः एव शब्दकौस्तुभे सन्ति। एतादृशशब्दकौस्तुभः भाष्यार्थेः उद्धृतः अस्ति। यथा भगवतः विष्णोः अलङ्कारभूतः लाञ्छनभूतः कौस्तुभः क्षीरसागरस्य मथनेन क्षीरसागरात् उद्धृतः, तद्वत् मया भाष्यार्थेः मथनं कृत्वा ततः शब्दकौस्तुभः उद्धृतः। तत्र शब्दकौस्तुभे निर्णीत एवार्थः, निर्णीतः एव अर्थः। तत्र यः शास्त्रार्थः अस्ति सः शास्त्रार्थः तत्र निर्णीतः अस्ति महाभाष्ये। महाभाष्यकारः सम्यक् तत्र लोडनं कृत्वा ततः सारभूतः अर्थः महाभाष्यकारेण गृहीतः अस्ति। स एव अर्थः शब्दकौस्तुभे अस्ति। शब्दकौस्तुभे अर्थः अपि निर्णीतः सम्यक्। स एव अर्थः इह मया कथ्यते। इह वैयाकरणमतोन्मज्जनम् इति ग्रन्थे मया कथ्यते। ततः उद्धृत इति अत्र अस्माभिरिति शेषः। कौण्डभट्टः वदति भूषणसारे। एवञ्च शब्दकौस्तुभ उद्धृतः इत्यस्य शेषः अस्ति, अनन्तर योजनीयः अंशः अस्ति अस्माभिः। एवञ्च अस्माभिः इत्युक्ते भट्टोजिदीक्षितैः अस्माभिः भट्टोजिदीक्षितैः उद्धृतः। भाष्यार्थेः शब्दकौस्तुभ उद्धृतः इत्युक्तिस्तु शब्दकौस्तुभोक्तानाम् अर्थानाम् आधुनिकोत्प्रेक्षितत्वनिरासाय। शब्दकौस्तुभोक्तानां भाष्यार्थेः शब्दकौस्तुभः उद्धृतः इति तत्र कारिकायाम् उक्तम्, आरम्भे एव उक्तम्। एवञ्च शब्दकौस्तुभः भाष्यार्थेः उद्धृतः उक्तेः अयम् आशयः। शब्दकौस्तुभे ये अर्थाः उक्ताः, यानि तत्त्वानि उक्तानि, तानि तत्त्वानि आधुनिकेन भट्टोजिदीक्षितेन उत्प्रेक्षितानि न सन्ति। आधुनिकेन केनापि किमपि उच्यते तर्हि तत्सर्वं स्वीकरणीयमिति नास्ति। अस्माकं तु शास्त्रं प्राचीनमस्ति। तत्र प्राचीनशास्त्रे यदस्ति तदेव अस्माभिः स्वीकर्तव्यम्। आधुनिकः कश्चन येन प्रकारेण उद्भावयति तर्हि सङ्कल्पे तर्हि
तत्सर्वम् अस्माभिः न स्वीक्रियते, जनैः न स्वीक्रियते, शास्त्र अनुसारिभिः न स्वीक्रियते. अतः आधुनिकेन उत्प्रेक्षितत्वं कल्पितत्वं निरसनीयं. तादृश आधुनिकोत्प्रेक्षितत्वं अत्रत्य सिद्धान्तानां नास्ति इति बोधनाय एवं भाष्याप्तेः शब्दकौस्तुभः उत्थुलः इति प्रथममेव उक्तम्. अन्यथा नाम यदि आधुनिकेन उत्प्रेक्षितः अर्थः तर्हि कौस्तुभे शब्दकौस्तुभे तर्हि तन्मूलकस्य कौस्तुभं मूलभूतं कृत्वा विरचितस्य अस्य वैयाकरणकारिकारूपस्य ग्रन्थस्य अपि आधुनिकोत्प्रेक्षितसारत्वापत्तौ शब्दकौस्तुभस्य सारः भवति. अतः आधुनिकोत्प्रेक्षित शब्दकौस्तुभस्य सारः भवति इति यदि आधुनिकोत्प्रेक्षितसारत्वम् आपद्यते तर्हि पाणिनीयानाम् अनुपादेयतापत्तेः पाणिनीयानाम् अस्वीकार्यता आपत्तिः स्यात्. अतः तादृश आपत्तिवारणमेव अत्र उद्दिष्टमस्ति. पाणिनीयैः अस्वीकार्यता न स्यात्, पाणिनीयैः स्वीकार्यता स्यात् एतासां कारिकाणां इत्याशयः. तत्र निर्णीतः इत्युक्तिरितोपि अधिकं जिज्ञासुभिः शब्दकौस्तुभे द्रष्टव्यमिति ध्वनीतुं. कारिकाः क्रियन्ते सङ्ग्रहेण प्रतिपादितुम्. अत्र वस्तुतः तद् एवम् उच्यते इति चेत् तत्र निर्णीतः इति कस्मादुच्यते? शब्दकौस्तुभे निर्णीतः इत्युक्तिः यदि एताभ्यः कारिकाभ्यः अस्माभिः ज्ञायमानम् अल्पं भवति, अधिकम् अस्माभिः ज्ञातव्यमस्ति इति पाठकानां मनसि चेत् तर्हि तैः शब्दकौस्तुभे अधिकतया विवृतं यदस्ति तद्द्रष्टव्यं. तदेव ध्वनीतुमेव तत्र निर्णीतः इत्युच्यते. अतः तत्र व्याकरणकारिकाणाम् अवगमनार्थं यैः यत्नः क्रियते तैः अधिकतया किमपि ज्ञातव्यं तैः शब्दकौस्तुभः पठनीयः. अनन्तरम् एतत् सर्वम् उक्तं मङ्गलरूपेण मङ्गलाचरणरूपेण भट्टोजीदीक्षितेन एवं कारिका उक्ता अस्ति. फणिभाषितभाष्यार्थेः शब्दकौस्तुभ उत्तरः तत्र निर्णीत एव अर्थः संक्षेपेण कथ्यते इति. अनन्तरम् इदानीं शास्त्रस्य मूलसिद्धान्तं प्रतिजानीते तत्र वस्तुतः शब्दाः सन्ति व्याकरणे. के शब्दाः इत्युक्ते चत्वारि पदजातानि नामाख्यातोपसर्गनिपाताः. एवञ्च निरुक्तकारेण चत्वारि पदजातानि नामाख्यातोपसर्गनिपाताश्च इत्युक्तमपि अस्ति. तद्वत् वैयाकरणेनपि निरुक्तं स्वीक्रियते. निरुक्तशास्त्रं व्याकरणशास्त्रस्य पूरकं भवति. तदेतत् विद्यास्थानं व्याकरणस्य कार्ष्ण्यमिति निरुक्तवचनम्. एतद् विद्यास्थानं निरुक्तशास्त्रं व्याकरणस्य कार्ष्ण्यं करोति, पूर्णतां करोति इति तत्र उक्तमस्ति. एवं भाषायां
शब्दाः सन्ति वयं सुबन्तं तिङन्तमिति वयं वदामः पुनः विशदतया वयं वदामः तर्हि नाम आख्यातं निपाताः उपसर्गाः एवञ्च निपातानाम् उपसर्गाणां च सुबन्तेषु अन्तर्भावः पुनः तिङन्तमस्ति एवञ्च सुबन्तं तिङन्तमिति पदं द्विविधमस्ति एवञ्च पदजाते पदसमूहे अत्यन्तं प्रधानं किमस्ति इत्युक्ते धातुः निरुक्तकारस्य अभिप्रायेण नामानि अपि धातुजानि नामान्याख्यातजानि इति शाकटायनो नैरुक्तसमयश्च इति तत्र प्रतिपादनमस्ति एवञ्च धातुः अत्यन्तं प्रधानं भवति तिङन्तम् अस्ति तिङन्तं तिङ्प्रत्यययोगेन धातुः निष्पन्नं भवति नामान्यपि धातुभ्यः एव निष्पन्नानि भवन्ति एवञ्च सर्वशब्दमूलभूताः धातवः एवञ्च धातोः अर्थः कः इति प्रतिपादनीयं धातोः अर्थप्रतिपादनमेव प्रथमप्रकरणे अस्ति तात्वर्थनिर्णयः इति प्रथमः प्रकरणविशेषः धात्वर्थप्रकरणम् अथवा धात्वर्थनिर्णयः अत्र अस्ति इति श्रुते सति धातूनां एकैकस्य अर्थविशेषस्य प्रतिपादनमत्र अस्ति इति न चिन्तनीयं सामान्यतः धातूनाम् अर्थः कः इत्येव निष्कृष्य प्रतिपादनमत्र क्रियते एवञ्च तद्विषये उच्यते अत्र प्रतिजानीते आचार्यः धात्वर्थं फलव्यापारयोर्धातुराश्रयेषु तिङः स्मृताः फले प्रधानं व्यापारस्तिङर्थस्तु विशेषणं फलव्यापारयोर्धातुः आश्रयेषु तिङः स्मृताः फले प्रधानं व्यापारः तिङर्थस्तु विशेषणम् एवञ्च फलव्यापारयोः धातुः एवञ्च फलव्यापारयोः वाचकः धातुः फलव्यापारयोः वाचकः धातुः अर्थात् धातुः वाच्यः अर्थः फलं धातोः वाच्यं व्यापारः धातोः वाच्यः एवञ्च फलव्यापारो धात्वर्थौ एवञ्च धातुः एकः धातुः एकैकस्य धातुः फलं व्यापारः इति अर्थद्वयम् एवं फलम् एकः अर्थः व्यापारः अपरः अर्थः यथा एकस्मिन् नाम्रवृक्षे एकस्मिन् वृन्ते फलद्वयं तिष्ठति तर्हि तद्वदेव पच इति एकः धातुः अस्ति तर्हि पच इति धातोः फलम् एकः अर्थः व्यापारः एकः अर्थः एवञ्च धातोः अर्थद्वयं विशदरीत्या प्रतिपादनम् आगमिष्यति आश्रयेषु तिङः स्मृताः आश्रये आश्रयः नाम फलस्य आश्रयः तद्वत् व्यापारस्य आश्रयः
एवञ्च फलस्य आश्रये अर्थे तद्वद् व्यापारस्य आश्रये अर्थे तिङः स्मृताः। एवञ्च पूर्वस्मिन् फलव्यापारयोर्थातुः इति पादे अत्रत्य स्मृताः इति बहुवचनस्य एकवचनं कृत्वा फलव्यापारयोः धातुः स्मृतः। अर्थात् फलव्यापारयोः वाचकत्वेन धातुः स्मृतः इति योजनीयम्। आश्रये इत्युक्ते कस्य आश्रये तिङः स्मृताः? एवञ्च तिङ आश्रयस्य वाचकः। तिङः अर्थः आश्रयः। एवञ्च कस्य आश्रयः? फलस्य आश्रयः, व्यापारस्य आश्रयश्च। एवञ्च तत्र कस्य तिङः आश्रयः अर्थः कस्य आश्रयः? फलस्य आश्रयो वा व्यापारस्य आश्रयो वा? कथं निर्णयः अस्ति तद् पश्चादुच्यते। पुनः आश्रयः व्याख्यानमस्ति आगामी भागे। आश्रयः फलस्य आश्रयः कर्म भवति, व्यापारस्य आश्रयः कर्ता भवति। अनन्तरं सम्यक् वर्णनं भविष्यति। फले प्रधानं व्यापारः तिङर्थस्तु विशेषणम्। फले प्रधानं, फले इति सप्तम्यः अर्थः निरूपितत्वं कल्पयामः। एवञ्च फलनिरूपितप्रधानं, फलम् आश्रित्य फलापेक्षया प्रधानं व्यापारः। एवञ्च व्यापारस्य फलनिरूपितप्राधान्यं भवति। एवञ्च फलमस्ति, व्यापारः अस्ति। एवञ्च यत्र फलमस्ति व्यापारश्च अस्ति इत्युक्तं तत्र उभयोः मध्ये प्राधान्यं कस्य अस्ति? व्यापारस्य अस्ति। फलजनकः व्यापारः, व्यापारजन्यं फलम्। अतः फलस्य व्यापारतुल्यं प्राधान्यं नास्ति। पुनः तत्रापि तिङर्थः अस्ति। तिङर्थः आश्रयः इत्युक्तं न केवलम् आश्रयः। आश्रयः इत्युक्ते फलाश्रयः कर्म भवति, व्यापाराश्रयः कर्ता भवति। एवञ्च तत्र पुनः अपि तिङर्थः कालः अस्ति, तिङर्थः संख्या अस्ति इत्यपि पश्चात् वक्ष्यते। एवञ्च तत्र तिङर्थः विशेषणं भवति। तिङर्थः विशेषणं भवति। तिङर्थभूतः कर्ता, तिङर्थभूतः भूतं कर्म, पुनः तिङर्थः संख्या, तिङर्थः कालः। एतेषां सर्वेषामपि विशेषणत्वमेव अस्ति। तद्विषयेपि प्रतिपादनं भविष्यति। धातुरिति तत्र कारिकायां फलव्यापारयोर्धातुः इति धातुरिति कथनं किमर्थं? तत्र किं योजनीयं? तत्र उक्तं फलव्यापारयोर्धातुराश्रयेतु तिङः स्मृताः इति। स्मृताः इत्युक्तं स्मृताः इत्यस्य तत्र फलव्यापारयोर्धातु इत्यत्र योजनं करणीयं वचनविरामेण। एवञ्च स्मृतः इति तत्र वचनविरामं कृत्वा योजयामः। धातुः स्मृतः। अत्र स्मृत इति वचनविरामेण अन्वयः। फलं विक्लित्यादि,
फलं किं ज्ञातुं जिज्ञासा अस्ति सर्वेषां, ज्ञातुम् इच्छा अस्ति। एवञ्च फलं किम्, एवञ्च पचु धातुः अस्माकं धातुपाठे भूसत्तायाम् एतवृत्तौ डुपचष्पाके इति क्रमः अस्ति। तत्र भू ततः एष उभयत्रापि फलस्य स्पष्टतया ज्ञानं न भवति, स्पष्टतया प्रतिनिधिः नास्ति। तत्रापि फलमस्ति परन्तु प्रतिनिधिः नास्ति। अतः तदनन्तरम् आरम्भे एव धातुद्वयस्य पठनादनन्तरं पचुधातुः उच्यते। एवञ्च पचुधातुं स्वीकृत्य तत्र फलस्य प्रदर्शनम् उचितं भवति। इदानीं पचति, ओदनं पचति, तण्डुलान् पचति इत्यादि वयं वदामः। तर्हि तत्र फलं किम्, एवञ्च एकैकस्य धातोः अर्थविशेषः अस्ति। तत्र अर्थविशेषे सर्वत्रापि धातोः अर्थभूतं फलमस्ति, धातोः अर्थभूतः व्यापारः अस्ति। एवञ्च पचति इत्यत्र तिङन्ते प्रयुक्ते, तत्र धातुः पचु इत्यस्ति। पचुधातोः फलं किं, फलं नाम विक्लित्तिः इति स्पष्टज्ञानार्थम् उच्यते। विक्लित्तिः इत्युक्ते क्लिन्दि नाम तत्र आद्रीभावः अस्ति, परन्तु विक्लित्तिः इति वयं वदामः विशेषक्लित्तिः, विशेषभूता क्लित्तिः अस्ति। एवञ्च विक्लित्तिः किमस्ति तद्, किमस्ति विक्लित्तिः? विक्लित्तिः तत्र जलस्य तथा अग्नेः योगेन अग्निसन्तापे कृते पाकावसरे पाककर्मावसरे अग्निसंयोगेन तथा जलस्य सम्बन्धेन अवयवशैथिल्यं यद्भवति, एवञ्च भोजन सुकरं वस्तु निष्पद्यते, तत्र तादृश अग्निसंयोग जलसंयोगेन च यत् फलं निष्पद्यते तस्य फलस्य नाम विक्लित्तिः वयं वदामः। फलं तत्र पचुधातोः अर्थभूतफलं विक्लित्तिः इति वयं वदामः। एवञ्च फलं विक्लित्यादि इति आदिशब्देन अन्यधातूनाम् अर्थभूतानि फलानि सन्ति, तेषामपि प्रतिपादनार्थं, तेषामपि अन्तर्भावार्थं फलं विक्लित्यादि इत्युक्तम्। एवं विक्लित्तिः फलं भवति। व्यापारः कः? व्यापारस्तु भावनाभिधा साध्यत्वेन अभिधीयमाना क्रिया।